दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
गुणनिका जन्म जलदौ निमग्नानां दृष्ट्वा मुरारिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिका जन्म जलदौ निमग्नानां दृष्ट्वा मुरारिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिका जन्म जलदौ निमग्नानां दृष्ट्वा मुरारिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी
जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकाय जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकाय जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि
गुणनिकाजन्म जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणारे भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दरिद्राणां चिन्तामणिगुणनिकाजन्म जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणारे भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दरिद्राणां चिन्तामणिगुणनिकाजन्म जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणारे भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि
जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
दारिद्राणां चिन्तामणिगुणनिकाशं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दारिद्राणां चिन्तामणिगुणनिकाशं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दारिद्राणां चिन्तामणिगुणनिकाशं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दारिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
गुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी
निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकाजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेव प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
दरिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दरिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरिस्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दरिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं
बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्ता मणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि स्फुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्ता मणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा स्फुररिपुमपेक्षो भवनयत स्वरूपी
दारिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दारिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि दारिद्राणां चिन्तामणिगुणनिकाजन्मजलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्मरोऽपि
जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौ निमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकां शरण्ये लोकानां तमहि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी
जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी दरिद्राणां चिन्तामणिगुणनिकायं जलदौनिमग्नानां दृष्ट्वा मुररिपुमरास्य भवति त्वदग्नि वाणिभ्यां भवयमरदो देवतगणैस्त्वमेकानेवसि प्रकटितवराभीत्य विनया भयात्रातुं दातुं बलमपि च वाञ्छा समधिकां शरण्ये लोकानां तव हि चरणार्वे मणिपुणो हरि स्वामाराध्या प्रणति जन सौभाग्य जनने पुराणानि भूत्वा सुररिपुमपेक्षो भवनयत स्वरूपी